ओम काल भैरवाय नमो नमः। दोस्तों, क्या आपके दुश्मन आपको परेशान कर रहे हैं? क्या शत्रुओं ने आपका जीवन मुश्किल कर दिया है? तो अब और नहीं। अगर आप अपने शत्रुओं को जड़ से सफाया करना चाहते हैं और हर बाधा को कुचलना चाहते हैं, तो आज हम आपको बताने जा रहे हैं भगवान शिव के सबसे प्रचंड रूप काल भैरव का वो महाशक्तिशाली मंत्र, शत्रु संहारक मंत्र। इस मंत्र से, जिसे 108 बार सुनने मात्र से आपके दुश्मन थर-थर कांपेंगे और उनका विनाश निश्चित है। यह मंत्र सिर्फ एक मंत्र नहीं, भगवान भैरव का वज्र है जो हर शत्रु पर प्रहार करेगा, चाहे वो शत्रु गुप्त रूप से हो या सामने, ये सबको मिट्टी में मिला देगा। काला जादू या कोई भी नकारात्मक शक्ति काल भैरव के इस मंत्र के सामने टिक नहीं सकती। तो तैयार हो जाइए पूरी श्रद्धा और प्रचंड ऊर्जा के साथ। इस मंत्र को 108 बार सुने, अपने शत्रुओं का ध्यान करें और मन ही मन कहें कि अब तुम्हारा अंत निश्चित है। आइए काल भैरव के इस प्रचंड मंत्र का श्रवण करें। ॐ भं भैरवाय आपदुत्तराणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुत्तराणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुत्तराणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुत्तराणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धरणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धरणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धरणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धरणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धरणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धरणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धरणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धरणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धरणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धरणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धरणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धरणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धरणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धरणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धरणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धरणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धरणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धरणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धरणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धरणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धरणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुत्तराणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं। ॐ भं भैरवाय आपदुद्धारणाय शत्रुनाशं कुरु। ॐ भं भैरवाय आपदुद्धारणाय तन्त्रं बाधां नाशय नाशय। ॐ भं भैरवाय आपदुद्धारणाय कुमारं रक्ष रक्ष। ॐ भं भैरवाय आपदुद्धारणाय साफल्यं देहि देहि स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय रुरुस्वरूपाय स्वाहा। ॐ भं भैरवाय आपदुद्धारणाय वज्रकवचाय हुं।